परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय अथैकविंशतितमः श्रीशुक उवाच इत्थं सरक्षसदनं पद्माकरसुगन्धिना निविशदवायुना वातं सगो गोपालकोच्युतः कुसुमितवनरादिशुस्पृथिङ्गाद्विजकुल हुष्टसरः सरिन्महिद्धं मधुपतिरवगाह्य चारयन्ताः सह पशुपालबलस्तुपूजवेणुं तत्प्रजास्त्रियास्तृत्य वेणुगीतं स्मरोदयं काश्चिदे परोक्षं कृष्णस्य स्वसखिभ्योद्वर्णयन् तद्वर्णयितुमारब्धाः स्मरन्त्यः कृष्णचेष्टितं नासकन् स्मरवेगेन विक्षिप्तमनसो नृप बरहापीडं नटवरवपुः कर्णयोः कर्णिकारं बिभ्रदवासः कनककपिशं वैजयन्तीं च मालां रन्ध्रान् वेणोरधरसुधया पूरयन् गोपवृन्दैर्वृन्दारण्यं स्वपदरमणं रामिषद गीतकीर्तिः इति वेणुरमं राजन् सर्वभूतमनोहरं श्रुत्वा व्रजस्त्रियः सर्वा वर्णयन्त्योभिरेभिरे गोप्य ऊचुः अक्षणवतां फलमिदं न परं विदामः सख्यः पशूननुबिभेषयतोर्वयस्यैः वक्त्रं व्रजेशसुतयोरनुवेणुजुष्टं यैर्वा निपीतमनुरक्तकटाक्षमोक्षं चूतप्रवालवरहस्तवगोत्फलब्जमालानुकृक्तपरिधानविचित्रवेषौ मध्ये विरेजतुरलं पशुपालगोष्ठ्यां रङ्गे यथा नटवरौ क्वच गायमानौ गोप्यः किमातरदयं कुशलं स्म वेणुर् दामोदराधरसुधामपि गोपिकानां भुङ्क्ते स्वयं यदवशिष्टरसं हृदिन्यो हृष्यत्वतोऽश्रुममुतोस्तरवो यथार्याः वृन्दावनं सखिभुवो वितनोति कीर्तिं यद्देवकी सुत पदाम्बुजलब्धलक्ष्मी गोविन्द वेणुमनुमत्तमयूरनृत्यं प्रेक्ष्यादृशानुवपरतान्यसमस्तसत्त्वं धन्याः स्म मूढमतयोऽपि हरिण्य एताः यानन्दनन्दनमुपात्तविचित्रवेषम् आकर्ण्य वेणुरणितं सह कृष्णसाराः पूजां दधुरविरचितां प्रणयावलोकैः कृष्णं निरीक्ष्य वनितोत्सवरूपशीलं श्रुत्वा च तत्क्वणितवेणुविचित्रगीतम् देव्यो विमानगतयः स्मरन्न सारा भ्रश्यत प्रसूनकबरा मुहुर्विनीभ्यः गावश्च कृष्णमुखनिर्गतवेणुगीत पीयूषमुत्तभितकर्णपुटैः पिबन्त्यः शावाः स्नुतस्तनपयः कबलाः स्मतस्थुर्गोविन्दमात्मनिदृशाश्रुकलाः स्पृशन्त्यः प्रायोपताम्बविहगा पुनयो वनेऽस्मिन् कृष्णेक्षितं तदुदितं कलवेणुगीतम् आरुह्य ये द्रुमभुजान् रुचिरप्रवालान् शृण्वन्त्यमीलितदृशो विगतान्यवाचः नद्यस्तदा तदुपधार्य मुकुन्दगीतामावर्तलक्षितमनोभव भग्नवेगाः आलिङ्गनस्थगितमूर्भिभुजैर्मुरारेर्गृह्णन्ति पादयुगलं कमलोपहाराः दृष्ट्वा तपे व्रजपशून् सह रामगोपैः सञ्चारयन्तमनुवेणुमुदीरयन्तम् प्रेम प्रवृद्ध उदितः कुसुमावलीभिः चक्षुर्व्यधात् स्वबपुषाम्बुदातपत्रम् पूर्णाः पुलिन्द्य उरुगाय पदाब्जराग श्रीकुङ्कुमेन दयितास्तनमण्डितेन तद्दर्शनस्वररुजस्तृणरोषितेन लिम्पन्त्य आननकुचैषु जहुस्तदाधिम् हन्ताय मद्रिरबला हरिदासवर्यो यद्रामकृष्णचरणस्परश प्रमोदः मानं तनोति सह गो गणयोस्तयोर्यत् पानीयसूयवसकन्धरगन्धमूलैः गागोपकैरनुवनं नयतोरुदार वेणुस्वनैः कलपदैस्तनुभृत्सु सख्यः अस्पन्दनं गतिमतां पुलकस्तरूणां निर्योगपाशकृतलक्षणयोर्विचित्रम् एवं विधा भगवतो या वृन्दावनचारिणः वर्णयन्त्योऽपिथो गोप्यः क्रीडास्तन्मयतां ययुः। जय जय श्रीमद्भागवते महापुराणे दशमस्कन्धे पूर्वार्धे वेणुगीतं नामैकविंशतितमः। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव
अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेदी। भक्तवत्सल भगवान को जय। श्रीमद्भागवत महापुराण को जय।